જય શ્રી સ્વામિનારાયણ। આવો સૌ સાથે મળી ઘરે બેઠા લાભાન્વિત થઈએ। આપણ સર્વેને ભગવાન શ્રી હરિમાં પ્રીતિ થાય, તેમના સ્વરૂપની દ્રઢતા થાય, આપણું જીવન ધર્મ જ્ઞાન વૈરાગ્ય ભક્તિથી સભર બને અને ભગવાન શ્રી હરિની પ્રસન્નતાના પાત્ર બનીએ। તીર્થધામ સરદારને આંગણે ઉજવાયેલ પવિત્ર અધિક માસમાં શ્રી હરિવાક્ય સુધા સિંધુ હોમાત્મક યજ્ઞ અનુષ્ઠાન પૂજ્ય સદ્ગુરુ સ્વામી શ્રી નિત્ય સ્વરૂપદાસજીના પાવન સાનિધ્યમાં વિદ્વાન સંતો દ્વારા સંસ્કૃત શ્લોક ગાન સાથે શાસ્ત્રોક્ત વેદોક્ત વિધિ સહ યોજાયેલ આપણે ઘરે બેઠા પુષ્પ અક્ષત વડે આહુતિ આપી। सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् सभूमिकौ सर्वस्य स्मृतवाद्यतिष्ठदशाङ्कुलम् पुरुष एवेतकौ सर्वं यद्भूतं जश्च भाव्यम् भूतामृतत्वशेषानो जतन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदेत् पुरुषः पादोऽस्येहा भवत् पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिष्टत मया कृष्णेन निहताः सार्जुनेन रणेषु ये प्रवर्तयिष्यन्त्यसुरा स्ते त्वधर्मं यदाक्षितो धर्मदेव तदा भक्ताद् अहं नारायणो मुनिः जनिषे कौशले देशे भूमो हि समगो द्विजः मुनिशापानृतां प्राप्ता नृषिंस्तात तथोद्धवं ततो वीता सुरेभ्योऽहं सद्धर्मां स्थापयन्नज सद्धर्मां स्थापयन्नज। बोलो स्वामीनारायण भगवाननी जय। श्री हरि कृष्ण महाराजनी जय। श्री राधारमण देवनी जय। श्री लक्ष्मी नारायण देवनी जय। श्री नर नारायण देवनी जय। श्री गोपीनाथ जी महाराजनी जय। श्री मदन मोहन जी महाराजनी जय। श्री काष्ठभंजन देवनी जय। अथ दुर्गपुर मध्यम प्रकरणस्य षड्विंशस्तरङ्गः स्वामिनारायणाय स्वाहा। शकाब्दे विक्रमार्कस्य नन्दाश्ववसुभूमिते एकादश्यां भाद्रशुक्ले वचोमृतमिदं हरेः स्वामिनारायणाय स्वाहा। तत्र दुर्गपुरे दुर्ग उत्तमस्य स भूभुजः वासुदेवालयस्याग्रे न्यषीदत्पीठ उत्तमे स्वामिनारायणाय स्वाहा। सीतवासावृतो भक्तेस्त्यागिभिर्गृहिभिश्च सह आनन्दयन्निजान् सर्वान् समुवाच स्वयं हितान् स्वामिनारायणाय स्वाहा। यस्तु स्याद्भगवद्भक्तस्तेन कार्यं प्रियं सदा कृष्णस्य च तदीयानां न प्रियं तु कदाचन स्वामिनारायणाय स्वाहा। भक्त्यन्तराय कर्ता तु स्वसम्बन्धी जनोऽपि चेत् तर्हि त्याज्यः स यत्नेन स्वस्वभावश्च तादृशः स्वामिनारायणाय स्वाहा। भगवद्विमुखानां च पक्षः कार्यो न कर्हिचित् भरतेन यथा मातुः पक्षपातः कृतो नहि स्वामिनारायणाय स्वाहा। आत्मज्ञानं च वैराग्यं यथा धर्मो य आत्मनः दृढः स्यात् गुणता तेषां कार्या भक्तेस्तु मुख्यतः स्वामिनारायणाय स्वाहा। एषा मन्यतमो यस्तु भक्तौ स्याद् अन्तरायकृत्
गुणोऽपि स तु विज्ञेयो नूनं दोष इवाहितः स्वामिनारायणाय स्वाहा एवं यो यो भवेद्दोषः स शोध्यः प्रयत्नतः न तु दोषोऽपि गुणवन् मान्यो मानि जनैरिव स्वामिनारायणाय स्वाहा भजतां राधिका कान्तं पुंसामेवा गुणः क्वचित् न ग्राह्योऽथ ग्रहीतव्यो गुण एव हि तद्गतः स्वामिनारायणाय स्वाहा योऽन्येषु दोषदर्शी स्यात् स्वस्मिंस्तु गुणदृक्पुमान् सत्सङ्गी हरिभक्तोऽपि सत्वर्धविमुखो मतः स्वामिनारायणाय स्वाहा कृष्ण तद्भक्तदोषेक्षा स्वगुणेक्षा च यस्य सः प्राप्तोऽपि पदवीमुच्चाम् अचिरेण ततः पतेत् स्वामिनारायणाय स्वाहा इत्युक्त्वा ब्रह्मवेवर्त पुराणोक्तां तदर्थिकां राधा श्रीदामपतन कथाम् अकथयत् स च स्वामिनारायणाय स्वाहा ततः स प्राह यो भक्तः स्वस्यैवागुणदृग्भवेत् गुणग्राही तथा अन्येषां तस्य भक्तिर्विवर्धते स्वामिनारायणाय स्वाहा विपरीतस्तु पुरुषो व्यवहारेति बुद्धिमान् भजन्नपि हरिं सोन्ते भविष्यति पराङ्मुखः स्वामिनारायणाय स्वाहा यो गुरुः स निजं शिष्यं साधु वर्त्मसु शिक्षयेत् यद्यादरेण शिष्यस्तु गृह्णीयाद्धितमित्यदः स्वामिनारायणाय स्वाहा तर्हि तस्मिन्ति प्रीतिर्गुरोर्भवति सर्वथा तथा च सोचिरेणेव सिद्धिमाप्नोति वाञ्छितां स्वामिनारायणाय स्वाहा एवं ममापि वचनं विदित्वा हितमात्मनः यो ग्रहीष्यत्यादरेण साधुर्वापि गृही पुमान् स्वामिनारायणाय स्वाहा तस्मिन् भविष्यति प्रीतिर्ममाप्यतिशयेन हि औदासीन्यं तथान्यस्मिन् इति जानितसत्तमः स्वामिनारायणाय स्वाहा इति प्रभोस्तस्य वचोऽमृतं ते निपीय सर्वेऽपि सदो निषण्णः सन्तो गृहस्थाश्च मुदं प्रपद्य तद्धारयन्ति स्म महादरेण स्वामिनारायणाय स्वाहा इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ ऊनषष्ट्यधिकशततमस्तरङ्गः स्वामिनारायणाय स्वाहा अथ दुर्गपुरमध्यमप्रकरणस्य सप्तविंशस्तरङ्गः स्वामिनारायणाय स्वाहा शकाब्दे विक्रमार्कस्य नन्दाश्ववसुभूमिते एकादश्याम् ऊर्जशुक्ले वचोऽमृतमिदं हरेः स्वामिनारायणाय स्वाहा तत्र दुर्गपुरे दुर्ग उत्तमस्य सवेश्मनः वितर्दौ दक्षिणास्यस्य न्यषीदन्मञ्चकोत्तमे स्वामिनारायणाय स्वाहा सीतसर्वाम्बरधरो नानाभक्तगणैर्वृतः मन्दारपीतधावलः पुष्पस्त्रक्षेखरार्चितः स्वामिनारायणाय स्वाहा पप्रच्छमुक्तानन्दं स साधुवर्यं पुरः स्थितं क्रोधोदये तु भवतो निमित्तं किन्नु वर्तते स्वामिनारायणाय स्वाहा मम तुत्पद्यते नैव क्रोधः स्वार्थस्य सिद्धये भूरि द्रव्यविनाशस्य कर्तर्यपि न मेस्तिरुट् स्वामिनारायणाय स्वाहा यदि कश्चित् धर्मलोपं कुर्याद्वारङ्गपीडनं गृह्णीयाद्वान्यायपक्षं तस्मिन् स्तुत्पद्यते हिरुट् स्वामिनारायणाय स्वाहा साप्यल्पिकाल्पवृत्तिश्च न ग्रन्थिं जनयत्यसौ कियत्कालं तिष्ठति ते क्रोधस्तद्वदसो ब्रवीत् स्वामिनारायणाय स्वाहा यदाहं कस्यचिद्वीक्षे वैपरीत्येन वर्तनं प्रतिपक्षं च साधूनां तस्मै क्रुध्याम्यहं तदा स्वामिनारायणाय स्वाहा किन्तु क्रोधः सद्य एव शान्तिमेति न तिष्ठति तमुवाच हरिः कीदृक् विचारोऽस्ति त्वया कृतः स्वामिनारायणाय स्वाहा स ऊचेते हरिः सम्यग् माहात्म्यं वेद्म्यहं हृदि अतो यथा प्रसन्नः स्यास्त्वं तथा कार्यमस्ति मे स्वामिनारायणाय स्वाहा क्रोधस्तवानभीष्टोऽस्ति ततस्तं न ददे हृदि दुःस्वभावं तथा वान्यं न रक्षामि तवा प्रियं स्वामिनारायणाय स्वाहा शुकादीनां सदाचारं दृष्ट्वा च महतां सदां तद्विरुद्धा नैव रक्ष्याद्दोषः क्रोधादयो हृदि स्वामिनारायणाय स्वाहा एवं विचार्य भगवन् न क्रोधः क्रियते मया
तमुवाच हरिः साधो विचारस्तेऽस्ति वै महान् स्वामिनारायणाय स्वाहा गुणातीतो विचारोऽयं प्राक् संस्कारवशात्तव हृदि जातोऽस्ति बलवान् क्रोधादीनां निवर्तकः स्वामिनारायणाय स्वाहा प्राक् संस्कारवतां पुंसां पौरुषं सिद्ध्यति द्रुतम् अन्येषां तु विलम्बेन देशकालानुसारतः स्वामिनारायणाय स्वाहा साहाय्यं विदधात्येव संस्कारः पौरुषस्य तु न तु केवल संस्कारः साधयेत् कार्यमीप्सितं स्वामिनारायणाय स्वाहा संस्कारस्येव हेतुत्वे श्रुतिस्मृतिषु वर्णितः विधयश्च निषेधाश्च भवेयुर्वे निराश्रयाः स्वामिनारायणाय स्वाहा अतस्त्वद्वन्मुमुक्षुस्तु पौरुषेणैव सर्वथा भगवत्प्रीतये जह्याद् अन्तर्दोषान् प्रयत्नतः स्वामिनारायणाय स्वाहा क्रोधोल्पोऽपि क्वचिद् यस्य दुर्बलेऽप्युद्भवेन्नरे तस्य कालेन स भवेत् सत्सु च स्वेष्टदैवते स्वामिनारायणाय स्वाहा कस्मिंश्चिदप्यतो नैव सङ्कल्पो मलिनः क्वचित् मुमुक्षुणा विधातव्यो भ्रंशकः सत्पथात् स यत् स्वामिनारायणाय स्वाहा अपि रङ्कं नरं कञ्चिद् अवमन्तुं क्रुधात्वहं नोत्सहेन्तर्यामि तया हरिं सर्वत्र वेद्मि यत् स्वामिनारायणाय स्वाहा अवमानः क्वचिद् यस्य प्रयोजनवशात् भवेत् तदन्तर्यामि कृष्णस्यावमानं तं च वेद्म्यहं स्वामिनारायणाय स्वाहा ततस्तद् अपराधस्य कारयामि क्षमापनं पूजया च प्रणामेन तद् अभीष्टार्पणेन च स्वामिनारायणाय स्वाहा स प्रसन्नो भवेद्यर्हि तदा स्वास्थ्यं भवेन्मम अन्यथा तु भवेद् भूरिरनुतापः स्वचेतसि स्वामिनारायणाय स्वाहा अतः सर्वेषु भूतेषु दयैवास्ति मम प्रिया अहिंसधर्म सिद्धिः स्यात् तय्येव खलु नान्यथा स्वामिनारायणाय स्वाहा अतित्यागोऽथाति दया त्वस्ति भक्त्यन्तराय कृत् अतो भक्त्यनुकूलैव दया त्यागश्च रक्षतां स्वामिनारायणाय स्वाहा अतोऽस्मत्सम्प्रदायेऽत्र मया त्यागः प्रवर्तितः कृष्णालय विधानादि भक्ति सिद्ध्यनुकूलकः स्वामिनारायणाय स्वाहा अल्पेऽपि सति हि त्यागे पृथिव्यां हर्युपासना यदि स्थास्यति तन्नॄणां श्रेयो भावि सहस्रशः स्वामिनारायणाय स्वाहा तुलसी पत्र पुष्पाणां शाकादीनां च चिन्वनं विना कृष्णस्य भक्तिस्तु न सिद्ध्येत् कार्यमेव तत् स्वामिनारायणाय स्वाहा ढुण्ढकानामिव ततो दया नास्मन्मते मता कृष्णभक्त्यनुकूलैव साकार्येत्येव निश्चयः स्वामिनारायणाय स्वाहा स्थैर्याय कृष्णोपास्तेर्हि मन्दिराणि मयाक्षितो कार्यन्त इति जानीत येन श्रेयो भवेन्द्रूणां स्वामिनारायणाय स्वाहा यथा शास्त्रं स्वस्वधर्मं पालयन्तो जनास्तु ये उपासनां करिष्यन्ति हरिर्यास्यन्ति ते मृतं स्वामिनारायणाय स्वाहा श्रुत्वा वाचं समुनीस्तथान्ये नारायणस्यागदराजतुल्यं हृदि प्रतोषं प्रतिपेदिरेते सदो निषण्णा गृहिणाश्च सर्वे स्वामिनारायणाय स्वाहा इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ षष्ट्यधिकशततमस्तरङ्गः स्वामिनारायणाय स्वाहा अथ दुर्गपुरमध्यमप्रकरणस्य अष्टाविंशस्तरङ्गः स्वामिनारायणाय स्वाहा शकाब्दे विक्रमार्कस्य नन्दाश्ववसुभूमिते तपस्याद्वितीयायां वचोमृतमिदं हरेः स्वामिनारायणाय स्वाहा तत्र दुर्गपुरे दुर्ग उत्तमस्य निजाश्रमे स न्यषीदत्पीठवरे सितवासावृतो निजैः स्वामिनारायणाय स्वाहा पौराणिकः कथां कृत्वा तमुवाच प्रयागजित् श्रीमद्भागवतस्यात्र समो ग्रन्थो न विद्यते स्वामिनारायणाय स्वाहा तमुवाच हरिर्ब्रह्मंस्तदस्त्युत्तममेव हि श्रीवासुदेवमाहात्म्यतुल्यो ग्रन्थस्तु नैव हि स्वामिनारायणाय स्वाहा धर्मो ज्ञानं च वैराग्यं भक्तिश्चात्र हि तत्त्वतः भवन्त्यहिंसयज्ञाश्च प्रोक्ताः श्रेयस्करा नृणां स्वामिनारायणाय स्वाहा ततो रामायणकथा प्रसङ्गाज्जानकीपतेः सगुणान् कथयामास महतो राजदुर्लभान् स्वामिनारायणाय स्वाहा
ततश्चोचे रघुपतिः शरणागतवत्सलः अस्ति किन्तु सदोषं तु शरणागतमुज्जति स्वामिनारायणाय स्वाहा मिथ्यापि लौकिकं दोषं सीतायां तु निशम्य सः पतिव्रतमपि जहौ सद्य एवाविचारयन् स्वामिनारायणाय स्वाहा मुक्तानन्दस्तदोवाच प्रकृतिस्त्विदृशी प्रभो रामानन्दस्वामिनोऽपि गुरोः अस्माकमासवै स्वामिनारायणाय स्वाहा उवाचाथ हरिः साधो प्रकृतिर्नेदृशी मम अतीवास्ति दया नित्यं पुरुषे शरणागते स्वामिनारायणाय स्वाहा दयालोः अपि मे प्रीतिर्भक्तद्रोहिणी तु क्वचित् न जायते हि पुरुषे त्यागिन्यपि गृहिण्यपि स्वामिनारायणाय स्वाहा कृष्णभक्तस्य यो दोषं ब्रूयात् तं शृणुयां यदि तर्हि सद्यो रुचिस्तस्मिन् जायते मम निश्चितं स्वामिनारायणाय स्वाहा तेन भाषितु कामोऽपि शक्नुयां नैव भाषणे ईदृशे वा रुचिस्तस्मिन् जायते मे स्वभावतः स्वामिनारायणाय स्वाहा यो भक्तपरिचर्यायां निरतः सर्वदा भवेत् तस्मिन् स्वतितरां प्रीतिर्मम साहजिकी भवेत् स्वामिनारायणाय स्वाहा कस्मिंश्चिद् अल्पकं दोषं दृष्ट्वा सद्यो रुचिर्न मे तस्मिन् स्याच्चाल्पकं दृष्ट्वा गुणं नैव प्रसन्नता स्वामिनारायणाय स्वाहा बहुकालं परीक्ष्यैव गुणो यस्य तु निश्चितः भवेत् स्वेनैव तस्मिंस्तु प्रीतिः स्यान्निश्चला मम स्वामिनारायणाय स्वाहा एवं दोषस्तु यस्मिन् स्यात् सोऽपि कालेन भूयसा स्वेन्नेव निश्चितः स्याच्चेत् तस्मिन् साद अरुचिस्तथा स्वामिनारायणाय स्वाहा न तु सद्यो गुणे दोषे दृष्टे वापि श्रुतेऽन्यतः कस्मिंश्चिन्मे भवेत् प्रीतिरप्रीतिर्वापि पुरुषे स्वामिनारायणाय स्वाहा यस्मिन् यावान् गुणः स्वेन निश्चितः स्यात् स तु क्वचित् केषाञ्चिदपि वाक्येस्तु हृदयान्नापगच्छति स्वामिनारायणाय स्वाहा गुणीयो भगवद्भक्तस्य भक्तोऽस्म्यहं तु वै न हि मे भक्तसेवाय अन्यदस्ति प्ररोचनं स्वामिनारायणाय स्वाहा यस्य यस्या भवद्भक्ते त्वरुचिः स पुरुषः गतिं प्राप्यापि महतिम् अधोगतिम् उपागमत् स्वामिनारायणाय स्वाहा अचलां पदवीं प्राप्ता वर्तन्ते महतीं तु ये तेऽपि साक्षात् कृष्णभक्तप्रसादादिति गम्यतां स्वामिनारायणाय स्वाहा भक्तानां प्रीणनाद् एव प्रीतो भवति वै हरिः द्रोहात् तेषां तु तत्कालम् अप्रीतः स भवत्यलं स्वामिनारायणाय स्वाहा भगवत्प्रीतिकामेन ततः पुंसा प्रयत्नतः प्रीणनीयः सन्त एव तद्भक्ताः परिचर्यया स्वामिनारायणाय स्वाहा न प्रीणयति यो भक्तान् स तु भागवताध्वनः पतिष्यतीति विज्ञाय प्रीत्या सेव्यस्त एव हि स्वामिनारायणाय स्वाहा यस्मिन् कृष्णस्य तद्भक्ताः प्रीताः सन्ति स पुरुषः भूतलस्थोऽपि विज्ञेयो ब्रह्मधाम्न्येव हि स्थितः स्वामिनारायणाय स्वाहा यस्मात् प्रीणाति न हरिः साधु सम्प्रीणनं विना अतो मुक्ता अपि नराः सेवन्ते सत एव हि स्वामिनारायणाय स्वाहा ममापि कृष्णसम्प्रीत्यै साधवः प्रतिजन्म हि प्रीणनीया भवन्तीति निश्चयोऽस्ति कृतो हृदि स्वामिनारायणाय स्वाहा एवमेव च युष्माभिः अपि सर्वैर्मदाश्रितैः साधु सम्प्रीणनस्यैव कर्तव्यो दृढनिश्चयः स्वामिनारायणाय स्वाहा शब्दब्रह्मण एषा तु वार्ता सर्वस्य साधवः साररूपेति जानीत मया निश्चित्य कीर्तिता स्वामिनारायणाय स्वाहा वेदादीनां रहस्यं च वार्तेषा मोक्षवर्त्मनि पुंसां जीवनरूपास्ति चरतां नात्र संशयः स्वामिनारायणाय स्वाहा मुक्तानन्दादयो भक्ता इत्युक्तास्तेन तत्क्षणम् एवमेवाचरिष्याम इत्युक्त्वा तं ववन्दिरे स्वामिनारायणाय स्वाहा सुधासमेनेति हरिरितेन श्रुतेन वाक्येन परां मुदां ते सन्तो गृहस्थाश्च सदो निषण्णास् तद्भक्तिभाजः सकलः समीयुः स्वामिनारायणाय स्वाहा इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ 61अधिकशततमस्तरङ्गः स्वामिनारायणाय स्वाहा अथ दुर्गपुरमध्यमप्रकरणस्य 39स्तरङ्गः स्वामिनारायणाय स्वाहा शकाब्दे विक्रमार्कस्य नन्दाश्ववसुभूमिते
શુક્લાષ્ટમ્યામ તપસ્યસ્ય વચોમૃતમિદમ હરેઃ સ્વામિનારાયણાય સ્વાહા. તત્ર દુર્ગપુરે દુર્ગ ઉત્તમસ્ય સવેશ્મનઃ વિતરદાવૂતગાસ્યસ્ય ન્યષીદન્મંચકોત્તમે સ્વામિનારાયણાય સ્વાહા. વૃતઃ સ્વભક્તૈર્બહુભિસ્ત્યાગિभिर्गृहिभिश्च સહ સીત સર્વાંબરધરઃ પુરઃ સ્થાનબ્રવીત્સતઃ સ્વામિનારાયણાય સ્વાહા. સાક્ષાત કૃષ્ણે ભગવતી યસ્યાસક્तं ભૃશં મનઃ ભવેत् તસ્ય તુ લક્ષ્માહં સ્ફુટમેવ વદામિ વઃ સ્વામિનારાયણાય સ્વાહા. અત્યદ્વચલન શ્રાन्तः સુપ્તः સ્યાચ્છ વસન્નિભः ઉત્થાય શક્નુયાન્નેવ સ્નાતું ભોક્તું ચ વા તતઃ સ્વામિનારાયણાય સ્વાહા. તથા વિધોऽपि યઃ શ્રુત્વા જાયમાનાં હરેः કથાં વાર્તાં વા સહસોત્થાય શૃણુયાદ અશ્રમો યથા સ્વામિનારાયણાય સ્વાહા. યદ્વા રોગાદિનાર્તઃ સ્યાદ અપમાનેન વાર્દિતઃ ભવેદથ હરેઃ શ્રુત્વા જાયમાનાં કથાં ક્વચિત સ્વામિનારાયણાય સ્વાહા. વાર્તાં વા સદ્ય ઉત્થાય નિરોગાદિરિવાદરાત શૃણુયાતાં સ વિજ્ઞેયો ભૃશાસક્તમના હરૌ સ્વામિનારાયણાય સ્વાહા. પ્રાપ્ય રાજ્યં મહદ્ધિર્વા નાના કાર્યાકુલોપી સન શ્રુત્વા વાર્તાં પ્રભો સદ્યઃ સ્યાન્નિઃસંગ ઇવોત્સુકઃ સ્વામિનારાયણાય સ્વાહા. અત્યાસક્તમના જ્ઞેયઃ સ ચ સાક્ષાદ રમાપતૌ ત્યાગીસોસ્તુ ગૃહી વાપી મુક્ત એવ ન સંશયઃ સ્વામિનારાયણાય સ્વાહા. મુક્તાનંદોથ તમ નત્વા પપ્રચ્છાશક્તિરિદૃશી કૃષ્ણેતિ સ્યાત્ ત્વયિ કથમ ઇતિ પૃષ્ટો બ્રવિદ્હરિઃ સ્વામિનારાયણાય સ્વાહા. પ્રાક સંસ્કાર ભવેદ્યસ્ય બલિષ્ઠસ્તસ્ય સા ભવેત સેવયા પ્રીણનેનાથ સા સ્યાत् તદ્વત્સતામપી સ્વામિનારાયણાય સ્વાહા. સુધામ ઇવાપીયસવાચમિત્થમ જગદ્ગુરોસ્તસ્ય મુનિಸ್ತથાન્યે સંતો ગૃહસ્થા નિખિલાષ્ટતોષમ પ્રપેદિરે ભૂરિતરમ સદહસ્થઃ સ્વામિનારાયણાય સ્વાહા. इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ द्विषष्ट्यधिकशततमस्तरङ्गः स्वामिनारायणाय स्वाहा. अथ दुर्गपुरमध्यमप्रकरणस्य त्रिंशस्तरङ्गः स्वामिनारायणाय स्वाहा. शकाब्दे विक्रमार्कस्य नन्दाश्ववसुभूमिते श्रीरामजन्मदिवसे वचोमृतमिदं हरेः स्वामिनारायणाय स्वाहा. तत्र दुर्गपुरे दुर्ग उत्तमक्षितिपस्य सह वासुदेवालयस्याग्रे न्यषीदस्वासने प्रभुः स्वामिनारायणाय स्वाहा. सीताम्बरधरः श्वेतपुष्पहारावतंसकः वृतो भक्तिः असङ्ख्यातेस्त्यागिभिर्गृहिभिस्तथा स्वामिनारायणाय स्वाहा. स्वाग्रोपविष्टान् सदसि त्यागिनः सोऽब्रवीत् प्रभुः श्रीमद्भागवतादीनि सच्छास्त्राणि भवन्ति हि स्वामिनारायणाय स्वाहा. वदन्ति तानि यद्यच्च तत्सत्यं न संशयः कलेः स्थानं सुवर्णं च स्त्रियस्तत्र प्रकीर्तिताः स्वामिनारायणाय स्वाहा. तस्मिंस्तासु कलिर्नूनं दृश्यते व्याप्त इत्यपि बहवस्त्यागिनो लोके तदर्थं पृष्ठताङ्गताः स्वामिनारायणाय स्वाहा. अपि धीरा नरा लोके कान्ता कनकदर्शने जायन्ते विह्वलः प्रायः सज्जन्ते तत्र चात्मना स्वामिनारायणाय स्वाहा. पदार्थद्वयमेतद्धि सर्वेषामस्ति बन्धनं कश्चिदेव बलं प्राप्य कारणं तस्माद्विमुच्यते स्वामिनारायणाय स्वाहा. प्रकृतेः पुरुषाच्चापि परं यद्ब्रह्म निर्गुणं तदैवेकं विदित्वा सत्तद्रूपं स्वं विभावयन् स्वामिनारायणाय स्वाहा. उपासेत परं ब्रह्म कृष्णं चानन्यभावतः अवरं ब्रह्मणो यत्तत्सर्वं विद्या च नश्वरं स्वामिनारायणाय स्वाहा. तुच्छं च मत्वा तत्राप्तस्तीव्रवैराग्यमेव यः पुमांस एव मुच्येत स्वर्णस्त्रीबन्धनात् खलु स्वामिनारायणाय स्वाहा. इतरे तु पुमांसोऽत्र मूर्खा वा पण्डिता अपि त्यागिनो गृहिणो नापि बध्यन्ते नात्र संशयः स्वामिनारायणाय स्वाहा. ते साधवः सत्यमितीश्वरस्य निपीय वाक्यामृतमस्य सर्वे सन्तोषमापुः परमं सदहस्थास् तदाश्रिताये गृहिणाश्च तेऽपि स्वामिनारायणाय स्वाहा. इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ
त्रिषष्ट्यधिकशततमस्तरङ्गः स्वामिनारायणाय स्वाहा। अथ दुर्गपुरमध्यमप्रकरणस्य 31स्तरङ्गः स्वामिनारायणाय स्वाहा। शकाब्दे विक्रमार्कस्य खनागवसुभूमिते चतुर्थ्यां नभसः शुक्ले वचोऽमृतमिदं हरेः स्वामिनारायणाय स्वाहा। तत्र दुर्गपुरे दुर्ग उत्तमस्य महीभुजः स्वावासवेदिकायां स निषण्णो भुन्निशासने स्वामिनारायणाय स्वाहा। सीताम्बरधरो भक्तेस्त्यागिभिर्गृहिभिस्तथा पुरःस्थैर्वीक्षमाणश्च पुराणश्रवणाद्रितः स्वामिनारायणाय स्वाहा। श्रुत्वा कपिलगीतां स्वस्वपौराणिकवक्त्रतः प्रसन्नश्च सुखासीनः स्वयमेवाब्रवीत् सतः स्वामिनारायणाय स्वाहा। यो वासुदेवो भगवान् अक्षरात् पर उच्यते स श्रीकृष्णः परं ब्रह्म सर्वकारणकारणं स्वामिनारायणाय स्वाहा। मायायां वीर्यमाधत्त स एव पुरुषात्मना अक्षरात्मा स पुरुषो मुक्तो ब्रह्मेति चोच्यते स्वामिनारायणाय स्वाहा। तज्ज प्रधान पुरुषद्वारा वैराजपुरुषः ब्रह्माण्डविग्रहः सद्यः प्रादुर्भवति वीर्यवान् स्वामिनारायणाय स्वाहा। यथा स्त्रीपुरुषद्वारा लोक उत्पद्यते सुतः तथा मायाधिपस्यासौ पुरुषस्योच्यते सुतः स्वामिनारायणाय स्वाहा। यथात्र लौकिकस्य स्तः पुरुषस्याकृति क्रिये तथैव तस्य त्यज्ञेये द्विपरार्धायुषः खलु स्वामिनारायणाय स्वाहा। यथा जीवात्मनोऽवस्था जाग्रत् स्वप्न सुषुप्तयः तथा स्थित्युत्पत्तिलयास्तस्यावस्था अपीडितः स्वामिनारायणाय स्वाहा। स्थूलं सूक्ष्मं कारणं च जीवस्येति वपुस्त्रयं विराट् सूत्राव्याकृताख्यं वैराजस्य वपुस्त्रयं स्वामिनारायणाय स्वाहा। वैराजस्यापि देहस्तु तत्त्वैर्हि महदादिभिः स्वस्वांशैरेव रचितो भवतीश्वरनोदितैः स्वामिनारायणाय स्वाहा। सजीव्यप्यस्य देहे च करणैः सह देवतः प्रविष्टा गोलकान् सर्वान् नोदतिष्ठत्तदापि सह स्वामिनारायणाय स्वाहा। भगवान् वासुदेवस्तु यदास्मिन् पुरुषात्मना प्राविशत्तर्ह्यसौ सद्य उदतिष्ठन्महाम्बसे स्वामिनारायणाय स्वाहा। वैराजोऽपि तदा सर्वः क्रियः कर्तुं शशाकसः स एव सर्वजीवेषु हरिः साक्षितया स्थितः स्वामिनारायणाय स्वाहा। सुषुप्तिरूपमायायाः परतोऽस्ति स च प्रभुः तथापि तं न जानाति जीवो देहादिसङ्गतः स्वामिनारायणाय स्वाहा। तद्दोषेण च तादात्म्यं सम्प्राप्येव च वर्तते क्रियादेहाभिमानेन कुर्वन् दुःखायते भृशं स्वामिनारायणाय स्वाहा। यदा सद्गुरुवाक्येन स्वस्वरूपं ततः पृथक् ब्रह्मैवेति विनिश्चित्य मननं कुरुते भृशं स्वामिनारायणाय स्वाहा। तदा तस्मिन् ब्रह्मधर्म मननस्यानुसारतः कृष्णध्यानप्रतापेन शनैराविर्भवन्ति हि स्वामिनारायणाय स्वाहा। ब्रह्माहं कृष्णदासोऽस्मीत्येवं यर्ह्यस्य निश्चयः सुदृढो जायते तर्हि मुक्तसंज्ञामुपैति हि स्वामिनारायणाय स्वाहा। कृष्णं विना यदा त्वेष उपास्ते देवतान्तरं देवलोकांस्तदा याति मुक्तिं तु हरिसंश्रयात् स्वामिनारायणाय स्वाहा। वैराजोऽप्येवमेवास्ति द्विपरार्धावधिस्वके देहे बद्धो वासुदेव ध्यानान् मुक्तिमुपैति च स्वामिनारायणाय स्वाहा। संकर्षणम् उपास्ते सो प्रलयेथ स्थितावपि प्रद्युम्नं च तथोत्पत्ताव अनिरुद्धाख्यमीश्वरं स्वामिनारायणाय स्वाहा। संकर्षणादयस्तिस्रो वासुदेवस्य मूर्तयः गुणात्मिका भवन्त्येव त्रिवर्गफलसिद्धिदाः स्वामिनारायणाय स्वाहा। उत्पत्त्यादिकार्यसिद्धिस्तदुपासनयास्य तु भवत्यथो मोक्षसिद्धिर्वासुदेवेकचिन्तनात् स्वामिनारायणाय स्वाहा। वासुदेवोपासनं च वैराजस्य न दुष्करं शुद्धान्तःकरणेत्वेन तत्सान्निध्यस्य सम्भवात् स्वामिनारायणाय स्वाहा। असावपि न कुर्वीत वासुदेवस्य सर्वथा उपासनां दृढां यावत् तावन्नेव विमुच्यते स्वामिनारायणाय स्वाहा। एवं हि साम्यमुदितम् अस्ति वैराजजीवयोः तद्विदित्वा कृष्ण एव सेव्यो निःश्रेयसाय तु स्वामिनारायणाय स्वाहा। सर्वावतार हेतुत्वं वैराजस्येव कीर्तितं
यत्श्रीभागवते तत्तु तदन्तर्यामिणो हरेः स्वामिनारायणाय स्वाहा कृष्णः पुरुषरूपेण प्रविश्यास्ते तदन्तरे तदभेदेनावतारास्तस्मादेव प्रकीर्तिताः स्वामिनारायणाय स्वाहा न हि केवल वैराजाद् अवतार कथास्ति सा हर्यावेशं विनाशो यद् उत्थातुम् अपि नाशकत् स्वामिनारायणाय स्वाहा वैराजस्थस्तु पुरुषो निरन्नो मुक्त एव सः मायां नियम्य तत्कार्य लिप्त एवास्ति सर्वदा स्वामिनारायणाय स्वाहा वैराजोऽस्ति पुमानीशो मायाधीशस्तु तत्त्वतः भोगान् भुक्त्वापि मायायाः प्रलये याति पुरुषं स्वामिनारायणाय स्वाहा वैराजपुरुषस्यास्य यत्सम्बन्धोऽस्ति मायया आविर्भवत्यतः सर्गकाले सौ पुरुषक्षणात् स्वामिनारायणाय स्वाहा अन्यो जीवस्तु मायाया वश एव हि वर्तते तद्भोगभुक्त्या दुःखी च प्रलयस्यां च लीयते स्वामिनारायणाय स्वाहा असङ्ख्यात यथा सन्ति जीवात्मनस्तथैव हि वैराज अप्यसङ्ख्याता भवन्तीत्यवगम्यतां स्वामिनारायणाय स्वाहा ब्रह्माण्डानि हि तद्देहास्तेषां संख्या न विद्यते ततस्तज्जीववैराज पुंसामपि न सामता स्वामिनारायणाय स्वाहा अन्तर्यामि तु सर्वेषां कृष्णात्मा पुरुषोऽस्ति यः सत्त्वेक एव भगवान् वेद ब्रह्मेति कीर्तितः स्वामिनारायणाय स्वाहा उत्पत्तिस्थितिसंहारकारणं जगतां च सः इत्युक्तवन्तं पप्रच्छ शुकानन्दमुनिस्तुतं स्वामिनारायणाय स्वाहा भगवान् वासुदेवस्त्वं करोषि पुरुषात्मना ब्रह्माण्डजननादीनि स्वतन्त्रः परमेश्वरः स्वामिनारायणाय स्वाहा ततो वेदे त्वमेवोक्तः पुरुषः पुरुषोत्तमः अतः केन विशेषेण बोध्याभिद्भवतोर्द्वयोः स्वामिनारायणाय स्वाहा श्रीहरिरुवाच स्वामिनारायणाय स्वाहा तयोरस्ति महान् भेदो जीववैराजयोरिव उपासकोऽस्ति पुरुष उपास्यो भगवान् हरिः स्वामिनारायणाय स्वाहा भेदो यथा वा वैराज तत्स्थ पुरुषयोरपि भवत्येवं तयोर्भेदो महानेवेति गम्यतां स्वामिनारायणाय स्वाहा बहवः सन्ति पुरुषा ब्रह्मरूपाश्च निर्गुणाः पुरुषोत्तममेकं ते सेवन्ते स्वामिनं तुतं स्वामिनारायणाय स्वाहा जीवमायेश पुरुष कृष्ण इति च पञ्चकम् अन्योन्यभिन्नं चानादि वर्तते मत औद्धवे स्वामिनारायणाय स्वाहा वार्ते दृशे तु बहुशः कृतास्ति पुरतो हि वः तथापि मननाभावात् सम्यक् तस्या न सा स्फुरत् स्वामिनारायणाय स्वाहा ततोऽस्या मननं कार्यं सर्वैः सम्यग् यतस्त्वसौ शास्त्रशब्दान्तरश्रुत्या नापगच्छेत् कदाचन स्वामिनारायणाय स्वाहा श्रुत्वेति वाचं हरिणोदितां ते सुधा समां साधुजनः शुकाद्यः भक्ता गृहस्थास्तु तुषोश्च सर्वे वार्तां च तां ते स्म लिखन्ति हर्षात् स्वामिनारायणाय स्वाहा इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ चतुःषष्ट्यधिकशततमस्तरङ्गः स्वामिनारायणाय स्वाहा अथ दुर्गपुरमध्यमप्रकरणस्य द्वाविंशस्तरङ्गः स्वामिनारायणाय स्वाहा शकाब्दे विक्रमार्कस्य खनागवसुभ्रूमिते पञ्चम्यां नभसः शुक्ले वचोऽमृतमिदं हरेः स्वामिनारायणाय स्वाहा तत्र दुर्गपुरे दुर्ग उत्तमस्य निजाश्रमे उपाविशत्स्वासने सौवृतो भक्तैः सहस्रशः स्वामिनारायणाय स्वाहा सीताम्बरधरः श्वेतपुष्पहारालिराजितः श्वेतपुष्पमया पीडकर्णभूषणशोभनः स्वामिनारायणाय स्वाहा स उवाच निजान् भक्ताः सम्बन्धः स्वकुटुम्बिनां सुदुस्त्यज इति वान्तर्भाति मेति विचारतः स्वामिनारायणाय स्वाहा स्नेहानुबन्धो बन्धूनां मुनेः अपि सुदुस्त्यजः इत्यपि श्रूयते वाक्यं भक्तो त्वेषोति विघ्नकृत् स्वामिनारायणाय स्वाहा बन्धुस्नेहमयो वृक्षः संच्छिन्नोऽपि पुनः पुनः प्ररोहति झटी वातो मूलोत्खातोऽस्य युज्यते स्वामिनारायणाय स्वाहा त्यक्तत्रिदेहाभिमतेर्ब्रह्मात्मेक्य दृढीकृतेः
दाढ्येन कृष्णभक्तेश्च युक्तस्य स्यात् स नान्यथा स्वामिनारायणाय स्वाहा बन्धुस्नेहविहीना ये साङ्गां भक्तिं नराकृतेः हरेः कुर्युर्जनास्ते तु भक्ता एकान्तिका मताः स्वामिनारायणाय स्वाहा स्वधर्म आत्मनिष्ठा च वैराग्यं मायिकार्थतः अंगान्येतानि भक्तेर्वे सन्ति तत्पुष्टिहेतवः स्वामिनारायणाय स्वाहा एकाकिन्येव भक्तिस्तु जीवं तारयितुं क्षमा देशकालादिवैषम्ये यान्ति धर्मादयश्च तां स्वामिनारायणाय स्वाहा भक्त्या केवल ये वासान् मुक्ता वै बहवो नरः धर्मादीनां तु साहाय्ये निर्विघ्ना सा भवेत् ध्रुवं स्वामिनारायणाय स्वाहा धर्माद्यैः केवलैर्मुक्तिर्न स्याद्भक्त्या तु सा भवेत् एतावान् हि विशेषोऽत्र विज्ञातव्यमुमुक्षुणा स्वामिनारायणाय स्वाहा श्रेयांसि बहुविघ्नानि भवन्तीति स्मृतेर्बुधः धर्माद्यैः सहितामेव कृष्णे विदधते हि तां स्वामिनारायणाय स्वाहा कुर्वद्भिर्भगवद्भक्तिं देशकालादयः शुभाः सेवनीयाः प्रयत्नेन नाशुभास्तु कदाचन स्वामिनारायणाय स्वाहा श्रुत्वेति तस्यामृततुल्यवाचं सभोपविष्टास्तदनुव्रताये सर्वेऽपि ते साधुगृहस्थभक्ताः प्रपेदिरे भूरितरं प्रहर्षं स्वामिनारायणाय स्वाहा इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ पञ्चषष्ट्यधिकशततमस्तरङ्गः स्वामिनारायणाय स्वाहा अथ दुर्गपुरमध्यमप्रकरणस्य त्रयस्त्रिंशस्तरङ्गः स्वामिनारायणाय स्वाहा शकाब्दे विक्रमार्कस्य खनागवसुभूमिते नभः कृष्णत्रयोदश्यां वचोऽमृतमिदं हरेः स्वामिनारायणाय स्वाहा तत्र दुर्गपुरे दुर्ग उत्तमस्य निजाश्रमे सिद्धसर्वाम्बरधरः स्वासने स उपाविशत् स्वामिनारायणाय स्वाहा त्यागिभिर्गृहिभिर्भक्तैः पुरःस्थैर्वीक्षिताननः स्वयमेवाब्रवीद् प्रीतः सतानानन्दयन् गिरा स्वामिनारायणाय स्वाहा कृष्णं भजामः सर्वेऽपि वयं तत्र पृथक् पृथक् स्वं स्वं भावं कथयत येन भक्तिः प्रतन्यते स्वामिनारायणाय स्वाहा भावं मदीयं तत्रादौ यूयं शृणुत वच्म्यहं कृष्णेतरपदार्थे मे प्रीतिर्नास्त्येव कुत्रचित् स्वामिनारायणाय स्वाहा तत्र प्रीतिं यदा विद्यां तं जह्यां तर्हि तत्क्षणम् अन्यथा मे सुखं न स्यात् स्मरेयं च न तं पुनः स्वामिनारायणाय स्वाहा यादृशस्तादृशो वापि कृष्णभक्तो भवेत्तु यः अरुचिर्न भवेत् तस्मिन् मम तद्भक्तिवीक्षणात् स्वामिनारायणाय स्वाहा नास्त्येषणामि पञ्चानां विषयाणां हृदि क्वचित् अनिच्छया बलात् प्राप्तांस्तान्यैव गणयाम्यहं स्वामिनारायणाय स्वाहा जन्मतोऽद्यदिनं यावत् स्वप्नेऽपि मम कर्हिचित् न हि स्त्रीद्रव्यसम्बन्धी भोगसङ्कल्पसम्भवः स्वामिनारायणाय स्वाहा अखण्डं भगवद्रूपे मनो मे वर्तते सदा बाह्यतस्तु हितायैव नृणां तत्स्नेहमीक्षये स्वामिनारायणाय स्वाहा एवं हि भगवत्प्रीत्ये भावो मे विहितो दृढः कथितः स यथावद्वो यूयं ब्रूतात्मनोऽथ तं स्वामिनारायणाय स्वाहा ततो यथा यथं सर्वे स्वं स्वं भावं तमब्रुवन् धर्मे ज्ञाने विरागादौ वृत्तिं भक्तो पृथक् पृथक् स्वामिनारायणाय स्वाहा भावं श्रुत्वा स भक्तानां तानुवाचः पुनः प्रभुः धर्मः सर्वेऽपि राजन्ते ब्रह्मचर्यव्रतेन वै स्वामिनारायणाय स्वाहा यत्नेनापि कृता धर्मास्तद्विना न फलप्रदाः देहे जीव इवेतद्धि धर्मेषु निखिलष्वपि स्वामिनारायणाय स्वाहा ब्रह्मचर्यवतामेव लोकेऽत्रापि परत्र च न दूरे भगवान् अस्ति तस्मात् सर्वाधिकं हि तत् स्वामिनारायणाय स्वाहा अष्टाङ्गं यत्र पश्यामि ब्रह्मचर्यमहं नरे तस्मिन् स्वाभाविकी प्रीतिरचला मम वर्तते स्वामिनारायणाय स्वाहा प्रायशोऽत्रत्य भक्तेषु ब्रह्मचर्यस्य दर्शनात्
મમાપ્યત્ર પુરે વાસો ભવતીત્યવગમ્યતામ. સ્વામિનારાયણાય સ્વાહા. ब्रह्मचर्यं दृढं यस्य स दूरस्थोऽपि मेन्तिके वर्तते थान्तिकस्थोऽपि तद्धि नस्त्वति दूरगः. स्वामिनारायणाय स्वाहा. બ્રહ્મચર્ય વ્રતવતઃ સેવા મે રોચતે ભૃશમ અતો મુકુંદ વર્ણિન્દ્ર સેવા મે સર્વદા પ્રિયા. સ્વામિનારાયણાય સ્વાહા. एतावत्कालपर्यन्तं मयाप्येतद्व्रतं दृढं क्रियते कार्यते चान्यस्तद्वार्ता क्रियते भृशं. स्वामिनारायणाय स्वाहा. બ્રહ્મચર્યચ્યુતિમ યસ્ય વિક્ષે તસ્મિન મમારુચિઃ ભૃશમ સદ્યો ભવતી વૈ ચિત્તે ખેદોપી તેન ચ. સ્વામિનારાયણાય સ્વાહા. वन्ध्यस्य पुंसः पुत्रः स्याद् वार्धके तन्मृतावथ तस्य यादृग्भवेच्छोकस्तस्य मेऽपि तथा भवे. स्वामिनारायणाय स्वाहा. અત એવ બ્રહ્મચર્યચ્યુતે વાર્તાપि કસ્યચિત ન કાર્યામેગ્રત ઇતિ यूयं પ્રોક્તા મયા પુરા. સ્વામિનારાયણાય સ્વાહા. अथ तं हरजिद्भक्तः पप्रच्छ विनयानतः ब्रह्मचर्यं दृढं स्वामिन् केनोपायेन सिद्ध्यति. स्वामिनारायणाय स्वाहा. તમુવાચ હરિસ્તત્ર સંત્યુપાયાસ્તુ ભૂરિશઃ તત્રાપि મુખ્યમ કથયે શૃણુ તે સાધનત્રયમ. સ્વામિનારાયણાય સ્વાહા. आद्यं मनोजयस्तत्र स तु स्याद् आत्मनिष्ठया कृष्णस्य नवधा भक्तौ मनसो योजनेन वा. स्वामिनारायणाय स्वाहा. યથેવ કસ્યચિત પુંસો ભૂતઃ કશ્ચિદ્વશે ભવેત તમ સ્વતંત્રમ ક્ષણમપી કુર્યાચેદ ભક્ષયેત સતમ. સ્વામિનારાયણાય સ્વાહા. तथा मनः स्वतन्त्रं चेत् कुर्यात् क्षणमपि हयः रहितं कृष्णभक्त्या तत्तमेव वृषमर्दये. स्वामिनारायणाय स्वाहा. અતો યથા ભૂતપતિર્ભૂતમ કર્મસુ સર્વદા નિયોજયેન મનસ્તદ્વદ યોજ્યમ કાર્ષ્ણે તુ કર્મણિ. સ્વામિનારાયણાય સ્વાહા. श्रवणे कीर्तने वापि स्मरणे वार्चनादिषु कृष्णस्यैव मनो योज्यं न स्वातन्त्र्ये तु तत्क्वचित्. स्वामिनारायणाय स्वाहा. એવં મનોજયેન સ્યાદ બ્રહ્મચર્યમ તુ તદ્દૃઢમ અષ્ટાંગ યોગાભ્યાસેન ભવેત તચ્ચ દૃઢમ તથા. સ્વામિનારાયણાય સ્વાહા. आहारनियमस्तत्र योगशास्त्रे प्रकीर्तितः प्राणायामस्तेन सिद्ध्येत् तद्दार्ढ्यं च भवेत् ततः. स्वामिनारायणाय स्वाहा. તૃતીયં સાધનમ ત્વસ્તિ સ્વધર્મેષુ સ્થિતિર્દૃઢમ તેષ્ટ દેહસ્ય નિયમાત તદ્દાઢ્યમ ભવતિ ધ્રુવમ. સ્વામિનારાયણાય સ્વાહા. एवं त्रिभिः साधनैस्तु जाते नियमने सति मनः प्राणशरीराणां ब्रह्मचर्यं दृढं भवेत्. स्वामिनारायणाय स्वाहा. ન હેતદ્દુષ્કરમ પુંસામ નિત્યમ અભ્યાસશીલિનામ સાધુનામ તુ વિશેષેણ તદુદ્યોગેક ચેતસામ. સ્વામિનારાયણાય સ્વાહા. अनेन नरदेहेन नास्ति किञ्चन दुष्करं स्वोत्साहमनसां पुंसाम् अभ्यासः क्रियते यदि. स्वामिनारायणाय स्वाहा. શબ્દાર્થ કઠિનમ કાવ્યમ અપ્યત્રાભ્યાસદાઢ્યતઃ સુસાધ્યમ જાયતે યદ્વત પઠનાદ્રત ચેતસામ. સ્વામિનારાયણાય સ્વાહા. मुमुक्षूणामपि तथा मनस्थैर्यादिवाञ्छितम् अभ्यासदार्ढ्येन नृणां सिद्ध्यत्येव न संशयः. स्वामिनारायणाय स्वाहा. સુધા સમાનામ ઇતિ તસ્ય વાચમ નિશામ્ય ભક્તઃ સતુ હર્ષમાપત અન્યેપી સર્વે મુનયઃ સદહસ્થાઃ પ્રાપુશ્ચ તોષમ ગૃહિણોપી ભક્તઃ. સ્વામિનારાયણાય સ્વાહા. इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ षट्षष्ट्यधिकशततमस्तरङ्गः. स्वामिनारायणाय स्वाहा. अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए. सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए. વર્ણિવેશરમણીયદર્શનમ મંદહાસરુચિરાનનાંબુજમ પૂજિतं સુરનરો તમેર્મુદા ધર્મનંદનમહં વિચિંતયે.
ओम श्री स्वामीनारायणाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री स्वामीनारायणाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री स्वामीनारायणाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री कृष्णाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री नारायणाय नमः। ओम श्री स्वामीनारायणाय ओम श्री स्वाहा। हरये नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री हरि कृष्णाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री घनश्यामाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री धार्मिकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री भक्तिनंदनाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री बृहस्पतिधराय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम शुद्धाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री राधा कृष्ण इष्ट देवताय नमः। ओम श्री स्वामीनारायणाय ओम श्री स्वाहा। मरुत्सत प्रियाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री काली भैरवाद्यति भीषणाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम जितेन्द्रियाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम जिताहाराय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम तीव्र वैराग्याय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री आस्तिकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री योगेश्वराय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री योग कला प्रवृत्ते नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री अति धैर्यवते नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री ज्ञानिने नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री परमहंसाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम तीर्थकृते नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। तीर्थिकार्चिताय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। क्षमानिधये नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम सदोनिद्राय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री ध्याननिष्ठाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री तपः प्रियाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम सिद्धेश्वराय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम स्वतंत्राय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम ब्रह्म विद्या प्रवर्तकाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री पाषण्डोच्छेदन पटवे नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। स्वस्वरूपाचल स्थितये नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। प्रशांत मूर्तये नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम निर्दोषाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम असुर गुरुवादि मोहनाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। अतिकारुण्यनयनाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। उद्भवाध्व प्रवर्तकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम महाव्रताय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। साधुशीलाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम साधु विप्र प्रपूजकाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। अहिंसा यज्ञ प्रस्तोत्रे नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। साकार ब्रह्मवर्णाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री स्वामीनारायणाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री स्वामिने नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री कालदोष निवारकाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। सत्शास्त्र व्यसनाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम सद्य सिद्धि समाधिकारकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री कृष्णार्चा स्थापन कराय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री कौलद्विषे नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम कलितारकाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। प्रकाश रूपाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम निर्दम्भाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। सर्वजीवहितावहाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री भक्ति संपोषकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री वाग्मिने नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम चतुर्वर्ग फलप्रदाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम निर्मत्सराय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम भक्तवर्मणे नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। बुद्धिदात्रे नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। अतिपावनाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। अबधृते नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। ब्रह्मधाम दर्शकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम अपराजिताय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री आसमुद्रांत सत्कीर्तये नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्रित संस्कृति मोचनाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। उदाराय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम सहजानंदाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री साध्वी धर्म प्रवर्तकाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री कंदर्प दर्पदलनाय नमः। ओम श्री स्वामीनारायणाय ओम श्री स्वाहा। वैष्णव कृतकारकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री पंचायतन सन्मानाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री नैष्ठिक व्रत पोषकाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। प्रगल्भाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम निःस्पृहाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। सत्य प्रतिज्ञाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। भक्तवत्सलाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम अरोषणाय
પૂર્ણાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. દીર્ઘદર્શિને નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. ષડૂર્મિ વિજયક્ષમાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. નિરહંકૃતયે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. અદ્રોહાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય સ્વાહા. ઓમ ઋજવે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સરોપકારકાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. નિયામકાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. ઉપશમસ્થિતયે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય સ્વાહા. ઓમ વિનયવતે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય સ્વાહા. ઓમ ગુરુવે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. અજાતવૈરિણે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. નિર્લોભાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. મહાપુરુષાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સ્યાત્મદાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સખંડિતાર્ષ મર્યાદાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. વ્યાસ સિદ્ધાંત બોધકાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. મનો નિગ્રહ યુક્તિજ્ઞાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. યમદૂત વિમોચકાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. પૂર્ણકામાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સત્યવાદિને નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. ગુણગ્રાહિણે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. ગતસ્મયાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સદાચાર પ્રિયધરાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. પુણ્ય શ્રવણ કીર્તનાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય સ્વાહા. ઓમ સર્વમંગલ સદરૂપનાના ગુણ વિચેષ્ટિતાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સ્વામિનારાયણાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સ્વામિનારાયણાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સ્વામિનારાયણાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય સ્વાહા. ઇતિ શ્રી જનમંગલ નામાવલી સમાપ્તા. જય સદગુરુ સ્વામી પ્રભુ જય સદગુરુ સ્વામી સહજાનંદ દયાળુ સહજાનંદ દયાળુ બળવંત બહુનામી પ્રભુ જય સદગુરુ સ્વામી ચરણ સરોજ તમારા વંદુ કર જોડી પ્રભુ વંદુ કર જોડી ચરણે શીશ ધરાથી ચરણે શીશ ધરાથી દુઃખ નાખ્યા તોડી પ્રભુ જય સદગુરુ સ્વામી નારાયણ નર ભ્રાતા દ્વિજ કુળ તનુ ધારી પ્રભુ દ્વિજ કુળ તનુ ધારી પામર પતિત ઉધાર્યા પામર પતિત ઉધાર્યા અગણિત નર નારી પ્રભુ જય સદગુરુ સ્વામી નિત્ય નિત્ય નૌતમ લીલા કરતાય અવિનાશી પ્રભુ કરતાય અવિનાશી 68 તીરથ ચરણે 68 તીરથ ચરણે કોટી ગયા કાશી પ્રભુ જય સદગુરુ સ્વામી પુરુષોત્તમ પ્રગટનું જે દર્શન કરશે પ્રભુ જે દર્શન કરશે કાળ કર્મથી છૂટી કાળ કર્મથી છૂટી કુટુંબ સહિત તરશે પ્રભુ જય સદગુરુ સ્વામી આયવસર કરુણા નિધિ કરુણા બહુ કીધી વાલે કરુણા બહુ કીધી મુક્તાનંદ કહે મુક્તિ મુક્તાનંદ કહે મુક્તિ સુગમ કરી સિદ્ધિ જય સદગુરુ સ્વામી જય સદગુરુ સ્વામી પ્રભુ જય સદગુરુ સ્વામી સહજાનંદ દયાળુ સહજાનંદ દયાળુ બળવંત બહુનામી
प्रभु जय सदगुरु स्वामी। बोलो स्वामीनारायण भगवान। अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए। सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए।